आशंका आर्भकयति पूर्वं केवलेन मन्दादशरीरेण रजः सर्वत्रैव आकृता रक्षा इदानीं सा द्रव्येनिति रक्षायां विशेष असकृता गोरजस्येति गोमेन सहितो गोकुरामुतिका पुनरंगेषु स्थापिता द्वादशंगानि भवन्ति पुरुषे द्वेषका वित्तेषु ते स्मार्तानि वा ललाटं बाहो मूल्येन हृदयं नाभिया आश्चर्यकण्ठं स्कन्धो कंठे मूर्धान् स्तनोवेति चिदबुद्धः चिदुर्बुधा नाम भी केशव नारायण माधव गोविंद विष्णु मधुसूदन त्रिविक्रमा वामनं श्रीधर ऋषिकेश पद्मनाभ दामोदरेति एवं इयं द्वितीय रक्षा निर्मिता आध्यात्मिकादिदैविकमः गोप्यैति पूर्वं कर्तुकर्मणो रसंस्कार कर्मणा एवं अद्य एक कर्तुरपि तृतीये प्रथमम् आत्मसंस्कार द्विविधो निरूपते सम्यक् पुष्ट सलिलादिति बहिः स्नानम् अन्तरां च वमनं च उक्तं ततो बीजमन्त्रान् एकादश आत्मनि न्यासं कृतवत्यः स्वस्मिन् आगतायां देवतायाम् अन्याम् अस्मिन् स्थापनेन अनुभव साक्षिकं भवति तस्यात् गीतादिदैविको दोष स्वात्मनं वा गृह्णीयात् बलिपुष्टे दोषस्य त्याजक ग्राहकत्वात् अग्निर्वैजान्तामिति अत्र तथोक्तम् आत्मनोऽपि द्विगुणा रक्षा कृता करणकर्तृभेदेन साक्षात् करणेन कर्तरि एव दोषसम्बन्धा तथा अङ्गेषु वक्ष्यमाणेषु केवान्तैरेव नामभिकरयोरिति करतलकर पुष्टाभ्याम् अङ्गुलीषु दक्षिणाङ्गुष्ठमारभ्य वा माम् अङ्गुष्ठपर्यन्तं सुपृथगिति करणेन रेखा सम्बध्यते तेन अङ्गुली चतुष्टयेन पर्वत्रयेन न्यासो भवति अङ्गुष्ठ्यम् अङ्गुष्ठपर्वतेति विधानात् पृथगिति दशन्यासा वा निरूपितम् मातृकन्यासादयो न्यासादयो एवम् आत्मनि अस्य सर्वदेवताधारभूता सत्यात् भिन्न प्रकारेण देवता सर्वबहिस्थिता विधाय बालस्य भगवत विजये एकादशभिर्न्यासा समं कुर्वन् कृतवत्य बीजानि स्थानानि च गोष्ठ्यान्ति भंगान्तरेण देवता प्रार्थना रूपेण रक्षां स्तोत्ररूपां वदन् अव्यादिति भगवता एकादश रूपाणि मूलतः प्रसिद्धानि वैष्णवतन्त्रे अन्यानि तु न समर्थानि उपडौनकानि आरोपिता सामर्थ्यानि वा भवन्ति तथा प्रथमं मञ्जः न जायते इति विकृत मूलभूत इति यावत् स्व अक्षरात्मको भवति स अक्षरात्मज अज भगवत अङ्घ्रिमं व्यात् अङ्घ्रिमं यम आध्यात्मिकं तथा आदिदैविक इति अन्तर्याम्यावतारादिरूपा पादत्वम् अस्येति निरूपणात् तथा स एव सर्व उपास्य रूपो भवति दुर्ग्नयत्वाद् आद्वाद् मान भवति इति बीजरूपाणि एतानि नामानि च विकृतानि भवन्ति ज्ञानोद्वयं सोऽद्यात् स्थूलाद् अग्रे सूक्ष्मभावान् एतद्वयं प्रमेय बलेन रूपद्वयेन निरूपितं प्रमाण बलेन च पुनर्पृथक् निरूपयति अथेति अनेन भक्ति मार्गेण ज्ञान मार्गेण च प्रमेय बलादेव सिद्ध्यतीति ज्ञानविदं प्रमाण बलेन च पुनर्पृथक् निरूपयन्ति अथ यतो उरोहाव्यात् सै प्रजनात्मक अच्युत यज्ञ सेवादिदैविक रूपं कटितटम् अद्यात् सै रक्षक न केनापि प्रकारेण च्युतेति वेदानां यज्ञानां च नित्यत्वाद् उक्त्वाहम् यस्य जठर मध्वान्नष्टेषु वेदेषु रक्षार्थमेन उदरं सर्वमेव जगत् कर्मणां परिपालयति यज्ञे पादुर्भूत हृतहृदयं केशवो व्यगात् क च ईश च केशोतयोरवसुखं यत्मैति
ब्रह्म शिवोर बुद्ध अहंकार नियामको अभी सुखदाता अंतर्यामी हृदय परिपालको भूयान हृदय सयो मध्य निम्न पुरोच उच्च स्थानम तनाम तद उपरि कंठादद पुरसी लक्ष्मी अपि वर्तते अतः तद व्यावत्यर्थम पदम इनस्तु कंठम तो शब्दो ब्रह्मांड मध्य स्थितम वक्तुम बहि स्थित्वा व्यावृत्तिमः इनः सूर्यो अंतः स्थितो नारायण स कंटकम मध्या सरस्वती तानांतरम तयमय आत्मकर्षसः ततो जगद रक्षायां स्थित क्रियाशक्ति विष्णुर्भुजम मध्यात् क्रिया भुजोरेव प्रतिष्ठितेति ततो भक्त बाधकत्व दैन्येषु समागतेषु तन्निवृत्त्यर्थं समागतो अवलंब बंधन कर्ता उरुक्रमो तद काशीराम ईश्वरो व्यदात् यस्तु संकर्षणरूप यसा केशो शीतकृष्णो रक्षामः चक्रांगतैति पुरुषस्य यावन्तो भागा बहिर्भवन्ति तेषु तत्र तत्र प्रयोजको रक्षा इति पार्थयन्ति अचिका चक्रपाणि चक्रो गृहीत्वा अग्रे रक्षतु पूर्वभागं परिपालयन्तु स गदः गदाधर गदा सहित पश्चाद्वेदात् पुष्ठभागं परिपालयतु ननु महत्व कथं पुष्ठभागं परिपालनमुच्यते तत् प्रार्थना हेतुमः हरिरास्ति सही सरदुकार्ता यथा वा प्रार्थनया गजेन्द्रम् आगतो उदितवान् न तु विमानस्य विचारितवान् अतः इदानीमपि प्रार्थनया पश्च हरि स्वयं उपस्थितः सन् परिपालयत्वा इत्यर्थ त्वत्पार्थयो दक्षिणवामयो धनुर्धरः असीधरश्च मधुसूदन अजनात् व्यदात् दक्षिणपार्श्वे धनुर्गृहीत्वा राक्षसान् ततत्यान् दुरादेव मारयतु अजनम् उत्तरपार्श्वे सर्वज्ञान् निसेव्य सर्वेषां जन्मादि सर्वदुःखनाशकः असि गृहीत्वा अविद्याच्छेदक व्यात आयुध्यो अपि स्वतः आसामर्थ्यं भवतेतुं भिन्नतया निर्गुणं चकारात् उत्तरत्र हरे वर्षादि मूर्तयो अपि पारयन्त्येवोक्तं कोणेषु चतुर्षु दिक्षु शङ्खं गृहीत्वा उरुगाय अवतु शब्दो हि सर्वेषां दैत्यानां दर्पहन्ता विष्णो मुख्यो इच्छानिल पुरितस्य दिवाक्य अतएव प्रत्येकं कोणेषु भिन्ना न उक्त्वा सोऽपि उरुगाय उरुभि नारदादपि गीयते इति अतः एकेनैव सर्वत्र रक्षां संभवति उपरि उपेन्द्र ताक्ष अवेदान् गरुडारूढ मन्वन्तरावतारूप गरुडस्यापि रक्षकत्वम् उभावपि उपैरेव भवत् क्षित्रो हलधर असङ्कर्षण अधो भागे पालयितुम् एवं प्रत्येकं रक्षामुक्त्वा सामान्यतमः पुरुष समतां पालयितुम् यस्य उदरे सर्वं वर्तयति स सर्वत्र तिष्ठति एवं बाह्य रक्षां मुक्त्वा आध्यात्मिकी आत्मेनसितः अभेदादिति पूर्वेण संबंध इंद्रियाणि दश चक्षुष चक्षुरूपत्वात् भगवत प्राण नारायण अवतु प्राणापानादि दश प्राण नारं जीवा समूहं तददायति प्रेरयति प्रवेशति इति वा प्राणमूलकं मे सर्वम् अतो नारायण प्राणाद् रक्षा अंतःकरण चतुष्टयस्य रक्षामः श्वेतदीप पतिर्वासुदेव श्वेतदीपस्य शुद्ध सत्वरूपत्वात् चित्तरक्षकश्च स भवत्येव अनिरुद्धो योगिभिः संराज्य अतो योगेश्वरं मनः अव्यदात् योगशास्त्रं च मनो मूलकाम बुद्धि प्रद्युम्न स वशकर्ता स बतवम् प्रोष्णि गर्भोजात् स एव वा आत्मनम् अहङ्कारम् भगवान् सङ्कर्षणो च स च अस्मात् पर चतुर्मूर्ता बुद्धः आत्मनं द्विरूपं च परपुरुषोत्तमः अव्यदात् देहं च भगवतः सर्वनियामको तुल्य आत्मदेशो गच्छन्तम्
गोविन्दं पातुं यथो सदा गवारोजकत्वात्